नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। गतदिने पठितं तत्र ईश्वरः विक्रमी, विक्रमः इत्युक्ते सम्यक् क्रमः, सम्यक् विशेषरूपेण क्रमणं यत्र अस्ति इत्युक्ते पराक्रमः इति। विक्रमः, पराक्रमः, प्रक्रमः, संक्रमः इत्यादि शब्दाः सन्ति। विक्रमः इत्युक्ते बहुबलम् इति अर्थः। यथा यदा कश्चन गच्छति विक्रमेण, कश्चन क्षत्रियः बहु पराक्रमी, तस्य गमनं यदि पश्यामः चेत् तस्य एकैकस्य पादस्य यत् चरणस्य स्पर्शः भूमौ भवति तदपि बहु सम्यक् भासते। दुष्टानां कृते किञ्चित् भयं भवति, सज्जनानां कृते सन्तोषः भवति। तस्य क्रमणमेव बहु एतदस्ति। सः युद्धार्थं गच्छति चेत् महापराक्रमी, तर्हि पराक्रमी इति। परा तस्य क्रमणं बहु उत्कृष्टं भवति इति, तादृशं पराक्रमं तत्र विक्रमः इत्युक्ते बहु बलवत् इति, तादृशमेव भवति। बलम् इति पश्यामः चेत् बलवान् इति। विक्रमी, धन्वी, धन्वी धनुर्धरः इति श्रीरामः इति। तर्हि मेधावी इति विषये चिन्तनीयमस्ति खलु अद्य। मेधावी, विक्रमः, क्रमः इति। अस्तु, गतदिने धन्वी इति विषये धनुर्धरः श्रीरामः इति। तर्हि श्रीरामः हिंसां करोति वा? धनुः धृत्वा किमपि सः श्रीरामः किमर्थं धनुं धृत्वा एव करोति? किमर्थं तेन स्वयमेव भवतु किमपि तस्य सज्जनं करोतु एकस्मिन् क्षणे एव इति चिन्तयति चेत् सः कर्तुं शक्नोति। एकस्मिन् क्षणे सम्पूर्णजगत् सज्जनान् कर्तुं सः शक्नोति। किन्तु भवान् इच्छति वा एकस्मिन् क्षणे एव सर्वे जनाः सज्जनाः भवन्तु, किन्तु मम जीवनम् एवं भवतु इति स्वस्य अपि इच्छाः सन्ति खलु। खुद का भी बहुत सारी इच्छा है ना, उसको भी पूर्ति करना है, तस्यापि पूर्णता करणीया। तर्हि भवतः एव इच्छा नास्ति, सर्वेषामपि बहवः इच्छाः भवन्ति, तर्हि तेषाम् अपि विरोधः न करणीयः। उनके विरोध तेषां विरोधं करोति चेत् द्वेषः अस्ति इति भवति। तर्हि सर्वेपि स्वयमेव किमपि इच्छां कुर्वन्ति, भवतु इच्छा भवतु इति सः त्यजति। अथवा इच्छाविरुद्धं, सर्वेषाम् इच्छाविरुद्धं सर्वान् पावनं करोतु, सर्वान् एवं करोतु इति चेत् अस्तु, सः इच्छाविरुद्धं कर्तुं शक्नोति। भवतः इच्छा एवमस्ति किम् एवं भगवान् करोति तद्विरुद्धं करोति इति। अहं किं वदामि सम्यक् न ज्ञायते प्रायशः, स्पष्टतया न वदामि, किन्तु भगवान् सर्वं कर्तुं समर्थः अस्ति। अ, अतः एव सर्वं कुर्वन् अस्ति, सर्वविधतयापि सः करोति। अ, किन्तु स्वस्य रावणस्य इच्छा अन्यत् अस्ति, तद्विरुद्धं किमर्थं सः द्वेषं करोति? अथवा केवलं रावणस्य नास्ति, रावणस्य आस्थाने विद्यमानेष सर्वेषामपि इच्छाः भिन्न भवति, तस्य प्रजानाम् इच्छाः भवन्ति। अ, पुनः लोके सर्वेषां कश्चन इच्छा, द्वेष इत्यादि भवन्ति। अस्माकं द्वेषः यदस्ति तद्विषये अपि तस्य द्वेष, इच्छा इत्यादि विषये सः अस्माभिः किमपि न वदति। भवान् द्वेषं कृतवान् अतः दण्डनं ददामि इति चेत् स्वयम् एवं न ददाति। अस्तु, भवतः इच्छा अस्ति वा, भवान् करोतु, स्वयमेव करोतु। भवान् शक्तिमान् अस्ति, भवतः कृते शक्तिर्दीयते,
यत्किमपि करोति तस्य परिणामं स्वयमेव भोगं करोतु, स्वयं भवतः इच्छानुगुणं करोतु इति आशीर्वदति, बलं ददाति तस्य कृतेपि। वयं सम्यक् रूपेण यदा अस्माकम् इच्छाः नष्टाः भवन्ति तदा भगवद् अनुसारमेव सर्वं सम्यक् भवति इत्येव अस्ति। तर्हि धन्वी धनुर्धरः अस्ति इति, तत्तु हिंसनं न करोति सः इत्यादि विषये वयं चर्चितवन्तः। पुनः मेधावी, मेधावी इति विषये किञ्चित् पश्यामः। अत्र भाष्ये किमस्ति? विद्यमान उत्तमो, तत्र हा, धनु भृतामहम् इति भगवद्वचनात् मेधा बहुग्रन्थधार धारण सामर्थ्यम। मेधा इत्युक्ते धारण सामर्थ्यम, बहुत सारे ग्रंथों को धारण करने का सामर्थ्य एवं इत्युक्ते बहून् विषयान् स्मर्तुं सामर्थ्यं मेधा इति। मेधा शब्दस्य सा यस्य अस्ति इति स मेधावी। बहु ग्रंथ धारणा सामर्थ्यम यस्य अस्ति, बहुत सारे विषयों को धारण करने का सामर्थ्य। अधुना बाल्यादारभ्य वयं बहून् विषयान् पश्यामः, कुत्रापि किमपि उत्तमान् विषयान् पश्यामः, तत्सर्वं धारणं भवेत् बुद्धौ, किन्तु वयं विस्मरामः। किन्तु मेधाशक्तिः यस्य अधिकः भवति सः एकवारम् उच्यते चेत् स्मरणे स्थापयति, केवलम् एकवारं। तर्हि मेधा, तत् मेधा यस्य अस्ति स मेधावी इति। मेधा जिसका है वो मेधावी है, तादृश सामर्थ्यं तस्य भवति इति। अस्मायामे अस्मायामेधास्त्रजो विनिः इति पातञ्जलिसूत्रे अस्ति इति। पाणिनीयवचनात् विनि प्रत्ययः मेधावी, वि इति प्रति विनि मेधावी इति आगतं खलु। मेधा प्लस वि, विनि प्रत्ययः इति अस्ति। व्याकरणरीत्या एवं युज्यते, तर्हि मेधावी इति शब्दः भवति। विचक्रमे जगद्विश्वं तेन, अस्तु विक्रमः। अधुना मे मेधावी शब्दस्य विषये भाष्ये एतावद् अस्ति। बहुग्रन्थधारण सामर्थ्यं मेधा, तत् अस्मिन् अस्ति इति मेधावी। तर्हि कोशे किमपि आगच्छति वा इति पश्यामि। मेधा शब्दं पश्यामः, मेधा इति शब्दं पश्यामः चेत् मेधावी, मेधा, अस्तु। मेधा शब्दः स्त्रीलिङ्गे अस्ति। मेधते, सङ्गच्छते, अस्यामिति, अस्याम संगच्छते, अस्याम मेधते, इसमें चला जाता है इत्युक्ते मेधायां यत्किमपि एकवारं वदामः तत्सर्वम् अत्र तिष्ठति इति। संगच्छते, अस्यामिति, इसमें संगमन होता है। मेधते, शिब शिद्भिदादि शिद्भिदादिभ्यो अंग इत्यंग, प्राप्। धारणावती बुद्धिः, धारणा बुद्धेः एव भेदः मेधा, बुद्धि का ही भेद है। धारणावती बुद्धि, जो धारण करने वाली बुद्धि। धरति, किं धरति? अस्माकं तत्र विषयान् धरति इति। धारणावती बुद्धिः मेधा। धारणा शक्ति, शक्तियुक्ता धीर मेधा, धारणा शक्तियुक्ता धी, धारण शक्ति युक्त बुद्धि को मेधा कहते हैं। तर्हि मेधते, संगच्छते, अस्याम, सर्वम बहुश्रुतम, जो बार बार श्रुत इसमें इसके अंदर प्रवेश करता है। विषयी करोति इति वा मेधा, यत बहुश्रुतम विषयी करोति, बार बार सुनने वाला विषय को विषयी करना तरह, इति मेधा। मेधृ य संज्ञे, मेधायाम सेमक्तात् सरोरित्यः,
आपबहुश्रुतिविषयीकरणं धारणम्। यदुक्तं धारणा बुद्धेः गुणविशेषः। यदुक्तं धारणा यदुक्तं धारणा बुद्धेः गुणविशेषः इति भारतः। पुनः माण्डूक्योपनिषदि अपि किमपि अस्ति। नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुधा श्रुतेन। मेधा से, बहुत बार सुनने से, प्रवचन से आत्मा नहीं मिलता है। एवं यमे वैशः वृणुते तेन लभ्यः अ, लभ्यः तस्यैष आत्मा विवृणुते तनु स्वयं स्वाम इति अस्ति। मेधाकरणम औषधम यथा। मेधा मेधा के लिए कोई औषधि तत्र आयुर्वेदे अपि उच्यते। शंखपुष्पी वचा सोमा। शंखपुष्पी, यथा शंखपुष्पं जानन्ति वा? तत्र एकं पुष्पं भवति, शंखाकारेण भवति। दृष्टं वा कदापि? श्रुतवती पूर्वे किन्तु न दृष्टम्। यदि अन्विषन्ति तर्हि शङ्खपुष्पं श्वेतवर्णीयं भवति, ब्लू कलर् भवति, एवमेव भिन्नभिन्नवर्णेषु भवति। अहं मम पिता तत् खादतु इति वदति स्म। अहम् अधुना जानामि। शङ्खपुष्पं भवति चेत् तस्य अन्तः किञ्चित् मधुरं भवति अन्तः। अ, तर्हि तत् खादन्ति स्म। अधुना अत्र किमर्थं सः वदति इति अधुना ज्ञायते। शङ्खपुष्पी वचा सोमा। वचा सोमा ब्राह्मी ब्रह्मसुवर्चला इत्येवं विविध पुष्प अथवा किमपि औषधानि, विविध औषध कह रहे हैं। अभया च गुडूची अभया च गुडूची च अटरूष कवा कवाकुची एतैरक्षस एतैरक्षसमयैर्भागैः एतैः अक्षसमैर्भागैः। अक्षसमैर्भागैः इत्युक्ते अत्र यत्किमपि उक्तं नेत्रसमः भागः स्वीकृत्य भागैः घृतं प्रस्थं विपाचयेत। घृतं प्रस्थम, घी में पाक करना चाहिए, आंख जितना इसको मिलाकर। कंटकारिया कंटकारिया रस पस्थम बृहत्या च समन्वितम्। एतद् ब्राह्मी घृतं नाम, एतत् सर्वं ब्राह्मी घृतम् इति वदन्ति। इसको ब्राह्मी घृतम्। एवम् आयुर्वेद तत्र स्टोर् मध्ये लभ्यते वा इति प्रष्टव्यं। किन्तु आधुनिककाले सस्यानाम् औषधीनां या शुद्धता अस्ति सा तथैव अस्ति इति वक्तुं न शक्यते। तदर्थमेव सर्वं कार्यं न करोति। तर्हि तर्हि ब्राह्मी घृतं नाम स्मृतिमेधाकरं परम्। एतत्तु स्मृतिः पुनः मेधाञ्च करोति इति अत्र दत्तमस्ति। स्मृतिमेधाकरं परम् इति गरुडे गारुडे गरुड गरुडपुराणे अस्ति। अस्तु। मेधाकरण मेधा अथवा गारुडम् इति किमपि आयुर्वेदस्य किमपि ग्रन्थः अपि भवितुमर्हति। मेधाकरगणो यथा सतताध्ययनं। मेधां कथं कर्तव्यं? मेधा कैसा होता है? मेधा कथं भवति? सतताध्ययनं, सतत अध्ययन से। तत्वज्ञानकथा तत्वज्ञानकथा कथा द्वारा तत्वज्ञानस्य कथा भवेत्। किमपि कथा तत्त्वं ज्ञापयेत्, तादृशकथया मेधा भवति। मेधाकरणं सतताध्ययनेन तत्वज्ञानकथा द्वारा। पुनः श्रेष्ठतन्त्रशास्त्रावलोकनं। श्रेष्ठतन्त्रशास्त्रावलोकनं तर्हि तन्त्रशास्त्रम् इत्युक्ते द्रष्टव्यं किमस्ति इति। सद्विजा सद् सद्विजाचार्य सेवा।
सद्भिर्जाचार्य आचार्यसेवा कर्तव्या तेन मेधा भवति इति पुराणं पुराणे एतत् सर्वम् उक्तं। किं किं करणीयं, मेधायाः कथम् अस्तित्वं भवति सतताध्ययनेन अथवा कथाद्वारा तन्त्रशास्त्रावलोकनं सद् सद्विजाचार्य सेवा आचार्य सेवा इत्युक्ते तस्य वस्त्रप्रक्षालनम्, आचार्यस्य आचार्यस्य तत्र दिनचर्यां सहकारः एतत् सर्वं करोति। पुनः दक्षप्रजापति कन्या विशेषः, वो दक्ष प्रजापति का एक कन्या विशेष है मेधा। यथा कीर्तिलक्ष्मी कीर् कीर्तिलक्ष्मी धृतिर्मेधा पुष्टिश्रद्धा क्रियामतिः इति वह्निपुराणे गणभेदनाम मध्ये धनं धनम् इत्यपि अस्ति इति निघण्टुः। मिधृ मेधृ संगमे च चकारात् हिंसामेधयोश्च मेधिः संगत्यर्थः इति माधवः। गज संगच्छते अनेन सर्वं तद्भव तब्दता हिंस्यते वा तद्वान् तद्वान् पुनः चौरादिभिः घ्नन्ति चैवार्थधारणात् इति महाभारतम्। महाभारते किमस्ति, संगच्छते अनेन सर्वं, सब कुछ इससे ही चलता है, मेधया एव सर्वं चलति इति मेधा, मेधते इति मेधा। पुनः तद् तद्वता हिंस्यते वा अथवा हिंस्यते, हिंसा होता है। यथा मेधा इत्युक्ते हिंसा इत्यपि अर्थः अस्ति। हिंस्यते यथा अश्वमेध इति तत्र उच्यते चेत् तत्र अश्वः हिंस्यते इति, मेध्यते इति मेधा इत्येवम् अस्ति। तर्हि तद्वता हिंस्यते वा तद्वान् तद्वान् चौरादिभिः घ्रन्ति अथवा चैवार्थकारणात् इति महाभारत। यद्वा मतौ जीयते, जो भी मति में धारण होता है, अर्जयितव्यम रक्षितव्यम दातव्यम इति धनवता बुद्धौ धनम धार्यते। धनवता बुद्धौ, धनवता बुद्धि में धन चाहिए, वैसे बुद्धि में अर्जितव्यम रक्षितव्यम दातव्यम, अर्जितव्यम रक्षितव्यम दातव्यम इति धारणं भवति। तत्र मतिः शब्दः उपपदे धातोः घञि अर्थे कविधानम् इति कहा। पुरुषोदरादित्वात् मतिशब्दस्य मे भावः इति तद्भाष्ये देवराज यज्वा इत्येवं तत्र एवमस्ति। किमपि मे भावः एतत् इत्युक्ते, सर्वं हा? क्षम्यतां, मे भावः मे मे भावः भावः इत्युक्ते मम भावः इति। इति तद्भाष्ये अवगतम्। देवराज देवराज याजी इति कश्चन अस्ति, देवराज याजी। सः एवं भाष्यं लिखितवान्। किमपि अस्तु, सम्पूर्णं तु अधुना नावगतं, किन्तु मुख्यतया मेधा शब्दः कुत्र कुत्र प्रयुक्तः इति स्पष्टं। तर्हि मेधा इत्युक्ते धीः बुद्धिः। यदि हिंसा इत्यर्थे स्वीकुर्मः चेत् तत्र मेधा किमपि, बुद्धिः किमपि हिंस्यति वा? नास्ति। इत्युक्ते किमपि दुष्टान् नाशयति इति, दुष्टविषयान् नाशयति अथवा किमपि सम्यक् धारणं कारयति, अच्छे तरीके से धारण करवाता है। एवं मेधा मेधते गच्छति इति। तर्हि धारणावती बुद्धिः मेधा। तर्हि
बहुग्रन्थधारणासामर्थ्यं मेधा इति अत्र दत्तं। तदेव अत्र अस्ति। तर्हि मेधावी, तादृशमेधावी अस्ति। कथं सा मेधावी? अधुना परमात्मा इति यः अस्ति, सामान्यतया किम् उच्यते? सः सर्वज्ञः अस्ति इति। तस्मिन् किमपि नास्ति। किमपि अधुना अहं करोमि तदपि स्मरणे भवति, तस्य तदपि धारणं भवति। अन्यः करोति तदपि धारणं भवति। किमपि विस्मृतम् इति न भवति इति। तथैव आधुनिकवैज्ञानिकान् पृच्छन्तु। आधुनिकवैज्ञानिकाः एवं वदति वा, अधुना भवता किमपि कर्म कृतं, यु डिड् सम्थिङ्ग्, तत्तु तथैव धारणं भवति खलु जगति। अग्रिमकर्म कर्तुं पूर्वतनकर्म कास् भवति। कार्यम् अग्रिमकार्यार्थं कारणं भवति। काज पहले का कर्म द्वितीय क्षण में होने वाला कर्म का कारण होता है। तर्हि तत्र यदि पृथिव्यां सह धारणा एव नास्ति, गत सेकेंड मध्ये जातं धारणमेव न भवति इति चिन्तयामः, मेधा एव नास्ति, तर्हि अग्रिमक्षणे कथं तस्य अनुवर्तनं भवति? तस्य धारणं भवितव्यमेव। तत्र अन्या गतिः एव नास्ति, अन्यत् नैव भवति। पूर्वं जातं धृति, तत्र धारणं भवितव्यमेव खलु। एवं कल्पितुमपि शक्यते वा? अधुना यत् कृतं तत् सर्वथा तत्र नामो निशान नहीं है, एवं किमपि भवति वा कस्यापि कर्मणः? एतादृशं किमपि अस्ति वा इति चेत् नास्ति। सर्वेषामपि किमपि किमपि एकम् अंशं भवत्येव तस्य कर्मणः। तथैव प्रकृत्यां यथा एवमस्ति, तथैव नेत्रस्य पुरतः भवतु, नेत्रस्य पृष्ठतः भवतु, अथवा यत्र कुत्रापि भवतु, ब्रह्माण्डे मूले मूले कोणे कोणे भवतु, अथवा अति सूक्ष्मस्तरे भवतु, अति स्थूल स्तरे भवतु, सबसे बड़े से बड़ा चीजों में ऐसा परिवर्तन हो, अथवा सूक्ष्मेषु सूक्ष्मेषु परिवर्तनं भवतु, सर्वं निरन्तरं चलति। कुत्रापि विस्मरणं नास्ति, कुत्रापि अधारणं नास्ति जगति। तदेव तत्र मेधा इति। सर्वं येन चलति स देवः। सब कुछ जिससे चलता है वही देव है, देवदेवः। सर्वं येन चलति सः देवदेवः। सब कुछ देवताः अपि येन चलन्ति स देवदेवः। तर्हि तादृशः देवदेवः, महादेवः, परमेश्वरः, परमपिता यः अस्ति, तस्य एकं क्षणं सूक्ष्मातिसूक्ष्मं, यथा मैक्रोस्कोप् द्वारा किमपि मैक्रो पश्यामः, ततोपि किमपि सूक्ष्मं भवेत्, ततोपि सूक्ष्मं किमपि भवेत्, परमाणु इति वा किमपि भवतु, ततोपि किमपि सूक्ष्मस्तरे कार्यं भिन्नं भवति। स्थूलस्तरे पश्यामः भिन्नमेव दृश्यते। सूक्ष्मस्तरे एकं भवति, स्थूलस्तरे एकं भवति, समग्रम् इति चिन्तयामः चेत् तदा किमपि अन्यत् सत्यं भवति। एवं यत्किमपि भवतु, दृष्टिकोणः सर्वमपि तत्र मेधयति, मेधते इति, चालयति, सब कुछ चलाता है, पुनः धारणं करोति इति मेधावी। वो धारण करता है इति मेधावी। पुनः मेधावी छिन्न संशय। अधुना मेधावी इति आगतम्। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। विक्रमः इत्युक्ते तदेव जातं, विक्रमी इति दृष्टं, तर्हि विक्रमः अपि दृष्टः। विक्रमे विचक्रमे जगत् विश्वं तेन विक्रमः। विश्वं विचक्रमे, विश्व को चलाता है। विना गरुडेन पक्षिणा क्रमाद्वा इत्युक्ते, हाँ, तत्र गरुड पक्षिणा क्रमते इति, इति विक्रमः इति वा वक्तुं शक्यते इति।
ऐसे भी कह सकते हैं। विक्रमः विना गरुडेन पक्षिणा क्रमाद्वा, अथवा विना, ओहो, विक्रमः इत्युक्ते क्रमः, विना क्रमते, विना इत्युक्ते गरुडेन, वि शब्दस्य अर्थः गरुडः इति। वि इत्युक्ते गरुडः, वि, आकाशे दृष्ट्वा बालकः वदति वि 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 वि, तत्र पश्यतु वि इति। गरुडस्य कृते वि इति किमपि स्वाभाविकं शब्दः अस्ति, तस्य एवं प्रयोगः। विक्रमः इत्युक्ते गरुडेन क्रमते इति। विना क्रमते, विना अर्थात् गरुडेन क्रमते इति विक्रमः इत्यपि, अथवा जगत् क्रामयति इति विक्रमः इत्यपि द्वयमपि भवति इति। तर्हि गरुडेन विक्रमः, गरुडेन कथं तस्य पादौ, सः सर्वत्र अस्ति खलु, किमर्थं सः गच्छति इत्यादि प्रश्नादिकं भवति। तर्हि तस्य तत्त्वं किमस्ति इति अवगन्तव्यम्। उसमें तत्त्व क्या है? गरुडेन, गरुड इत्यस्य तत्त्वं किमस्ति? गरुडतत्त्वं किम् उच्यते? क्रमणतत्त्वं किम् उच्यते? तर्हि गरुडेन क्रमणं करोति इत्यत्र तत्त्वं किम् अस्ति? वास्तविकतया किमस्ति? केवलं वयं कल्पनां कुर्मः, एकः गरुडः अस्ति, गरुडः इत्युक्ते मम बुद्धौ एषः एव गरुडः, मेरे बुद्धि में गरुड़ का अर्थ इतना ही है, तर्हि तस्य उपरि क्रमणं नाम केवलम् एतदेव, ऐसा ही है। तर्हि विक्रमः इत्युक्ते गरुड़ में ऐसा बैठकर ऐसा घूमता, तथा नास्ति। तत्र तत्त्वं किमस्ति? गरुडतत्त्वं किम्? विक्रमणतत्त्वं किम्? विक्रमत्वं नाम किम् इति एकवारं पश्यामः चेत् सम्यक् ज्ञायते। तद्विषये अधुना एव मया वक्तव्यम्, इत्युक्ते गरुडः इति किमर्थम् उच्यते इत्यादि एकवारं तत्र चिन्तनं करणीयं। गरुडः एव तस्य वाहनं किमर्थमस्ति? एतत् पुराणादिकथासु यदि पश्यामः, बहु सूक्ष्मरूपेण सम्यग् रूपेण प्रयच्छन्ति तत्र तत्त्वम्। उदाहरणार्थं रामस्य बालकाण्डे राक्षसान् नाशयन्ति किल, तत्र बालकाण्डे रामः यज्ञरक्षणार्थं तत्र एतान् मारयति, कान्? उम्, राक्षसान्, मारीच सुबाहुं मारयितुम् आगच्छति यज्ञरक्षणार्थं। तर्हि तत्र एकं तत्त्वमस्ति, बहु सूक्ष्मरूपेण प्रयच्छन्ति। यथा राक्षसाः कामक्रोधादिस्वरूपाः इति तत्र दत्तं। ये कामक्रोधादिस्वरूप है राक्षसाः इत्युक्ते केवलं बहिः विद्यमानराक्षसानां विषये न उच्यते, अत्र अन्तः विद्यमानराक्षसानां विषये उच्यते। अत्र अस्माकं शरीरम् एकम् आश्रममस्ति, यथा सिद्धाश्रमम् इति अस्ति। अस्माकं शरीरमेव, हमारा शरीर ही एक सिद्धाश्रम है, यत्र विश्वामित्रः यज्ञं करोति। इत्युक्ते अस्माकं शरीरे अस्माकं प्रत्येकं कर्म यज्ञमयं भवेत्। हमारा प्रत्येक कर्म, हम जो जो करते हैं वो यज्ञ के लिए करना चाहिए। सर्वथा यज्ञः भवेत्, जीवनं यज्ञमयं भवेत्। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। यज्ञार्थमेव कर्म कर्तव्यं, नो चेत् बन्धनं भवति अस्माकं जीवनम् इति उक्तम्। इत्युक्ते समर्पणं भवेत् इत्येव। दूसरों के लिए ही कर्म करना चाहिए। यज्ञं नाम परोपकारः इति अत्र चिन्तयामः। यदि तत् कर्तुं राक्षसाः अत्र विघ्नकारिणः, राक्षसाः अत्र विघ्नं कुर्वन्ति। के ते राक्षसाः? कामक्रोधादिस्वरूपाः मारीचस्वभावः। यज्ञं कर्तुं यदा गच्छामः, तर्हि कामक्रोधादि आगत्य किमपि यज्ञविरुद्धं बुद्धौ स्थापयन्ति। बुद्धि में यज्ञ विरुद्ध विषयों को डालते हैं ना, तर्हि तथा भवति। तदा यदि रामः, रामः इत्युक्ते आनन्दः यः अस्ति, आनन्दस्वरूपः, सः अन्तः प्रविशति चेत्, राम अंदर प्रवेश करता है तो तत्र किं भवति? एते राक्षसाः मरिष्यन्ति इति। आश्रमे रामस्य प्रवेशः भवति चेत् सर्वेषां नाशः राक्षसानां भवति इत्येवं तत्त्वम् एवमपि अस्ति। बहिः कथा तद्रूपा अस्ति, तत्त्वं बहिः अपि दर्शितमस्ति इतिहासरूपेण।
बाहर भी दिखाया गया है इतिहास के रूप से। पुनः अन्तः अपि एतत् सत्यम् अधुनापि चलति इति। अधुनापि अत्र यज्ञः भवेत्, राक्षसाः सन्ति, रामः प्रवेशः करणीयः इति अत्र। तर्हि सर्वत्र गरुडगमनम् इत्युक्ते गरुडगमन इति किमर्थम् उच्यन्ते वदन्ति? तद्विषये तत्त्वं किम् अस्ति इति एकवारम् अवलोकनीयम्। भवतु अत्र अधुना एतावत् भवतु। विक्रमः क्रमः इति अग्रे आगतं। तर्हि तथा क्रमणात् क्रमहेतुत्वाद्वा क्रमः। क्रमणात् चलता है, क्रमणात् क्रमहेतुत्वात् चलता है और चलाता है। तत्र द्विविधं कारणमस्ति, अतः क्रमः इति अस्ति। क्रमणात् इत्युक्ते गच्छति, सर्वदा क्रमति इत्युक्ते सर्वत्र क्रमति, सब जगह वो चलता है। अत्र न गच्छति इति नास्ति। यथा सूर्यकिरणः सर्वत्र क्रमते इति क्रमः इत्युक्ते तथापि तस्य क्रमणं सर्वत्र अस्ति। जगतः मूले मूले कोणे कोणे अनन्ते विश्वे, अनन्ते जगति, अनन्ते ब्रह्माण्डे, सूक्ष्मे स्थूले सर्वत्र तस्य क्रमणम् अस्ति इति क्रमः, अथवा क्रमणस्य कारणं। ये दुनिया चल रहा है ना, इसका कारण होने के कारण क्रमः इत्येवम् आगतम्। एतद्विषये एतावत् भवतु, पुनर्मिलामः। किमपि वक्तव्यमस्ति चेत् वदन्तु। तत् गरुडस्य तत् मनः तत्त्वा अपि देवताः अपि अस्ति इति ते उच्यन्ते। हा? मनः तत्त्व अभिमानी देवता इति अस्ति किल? मनसि तत्त्व अभिमानी देवता गरुडः ओहो, अस्ति इति अपि मनस्तत्त्वाभिमानी देवता मध्वभाष्ये गरुडः अस्ति। इति। रुद्रगरुडशेष इति ओहो। त्रयोः अपि। पुनः शेषशयनं, गरुडगमन, शेषशयन इत्यादि विषये एकः तु अस्माकं मनस्तत्त्व, बुद्धितत्त्व इत्यादि सर्वं कृत्वा उच्यते। अस्तु, तद्विषये दीर्घतया सम्यक् रूपेण ज्ञातव्यम्। तर्हि यथा अन्तः यः आत्मा अस्ति, सः मनश्चैतन्यम् आधारं कृत्वा, मनः इति वाहनं कृत्वा सः अत्र क्रमति इति। जगति क्रमणं करोति। यह आत्मा मन को वाहन करके क्रमण करता है। पुनः गरुडः इत्युक्ते किमपि इतोपि गूढार्थः भवति, पश्यामः अग्रे। अथवा श्वः इतोपि अवलोकयामः। भवतु। अस्तु, अस्तु, धन्यवादः। धन्यवादः। एषा गार्गी भगिनी, श्रोतुं सन्तोषः भवति वा? हाँ भैया, बहुत अच्छा लग रहा है। कियत् कालं शृणोति एतत् सर्वं? नहीं हाँ? समझ आया। कितना कितना कियत् कियत् शृणोति, कितना परसेंट आप सुनते हो? पूरा 100% सुनने एकाग्रता से सुन सकते हैं, या कितना परसेंट एकाग्रता रहता है? कति प्रतिशतम् एकाग्रता भवति वचनेषु, वचनों में? जब आप हिंदी में समझाते हैं तो पूरा समझ में आता है, कुछ संस्कृत भी, लेकिन हाँ। अच्छा, आप ये कह रहे हैं कि हम कितना समय ध्यान से सुन पाते हैं? हाँ, ध्यान से सुन पाते हैं। हाँ। अच्छा, ध्यान से सुनने का जब काम रहता है थोड़ा सा हट जाते हैं, उसके बाद फिर आ जाते हैं। तर्हि अब कियत् प्रतिशत कितना प्रतिशतम, होता कितने परसेंट लगभग है? आज का? आज का कहें तो 50% कह सकते हैं। अस्तु, अस्तु, सन्तोषः। दीपशिखा भगिनी सर्वान्ते आगता, सा आगच्छति चेदेव आनन्दः। हा, सर्वं कुशलमस्ति वा दीपशिखा भगिनी? प्रणमामि, सुप्रभातम्। आं, सर्वं कुशलम्। अधुना समापयामि, पुनर्मिलामः। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै
नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु। धन्यवादः। श्रीकृष्णार्पणमस्तु।